शुभम अध्ययन अधुना वयं सर्वे नूतनं पाठं पठामः अत्र पश्यन्तु शब्दरूप प्रकरणम् एतत् शब्दरूप प्रकरणम् अष्टमी नवमी तथा दशमी कक्षायां कृते अपि उपयोगः अस्ति शब्दरूप प्रकरणम् उपयोगार्थे वयं सुप् प्रत्ययः उपयुज्यते अहम् अत्र सुप् प्रत्ययस्य उपयोगं कृत्वा शब्दरूपाणां एकं प्रकरणं लिखितवती शब्दरूप प्रकरणे तथा संज्ञा शब्दे षट् भागाः सन्ति अस्मिन् एकः भागः अजन्तपुल्लिङ्गशब्दः द्वितीयः भागः अजन्तस्त्रीलिङ्गशब्दः तृतीयः भागः अजन्तनपुंसकलिङ्गशब्दः तदनन्तरं चतुर्थभागः हलन्तपुल्लिङ्गः पञ्चमः हलन्तस्त्रीलिङ्गः षष्ठमः षट् भागः हलन्तनपुंसकलिङ्गः अधुना वयम् अजन्तपुल्लिङ्गशब्दाः अकारान्त पुल्लिङ्गशब्दान् पश्यामः अत्र अहम् अनेकानि उदाहरणानि लिखितवती उदाहरणार्थे रामः जनकः नृपः पिकः बकः चटकः नरः बकः चटकः नरः अधुना नर शब्दम् उपयुज्य अहम् अत्र लिखितवती सुप् प्रत्यये अत्र विभक्ति सन्ति प्रथमा विभक्ति द्वितीया विभक्ति तृतीया विभक्ति चतुर्थी विभक्ति पञ्चमी षष्ठी सप्तमी तथा संबोधन प्रथमा विभक्तियाः उपयुज्य अत्र पश्यन्तु नरः नरौ नराः नरं नरौ नरान् नरेण नराभ्यां नरैः नराय नराभ्यां नरेभ्यः नरात् नराभ्यां नरेभ्यः नरस्य नरयोः नराणां नरे नरयोः नरेषु हे नरः हे नरौ हे नराः अन्येकम् उदाहरणं पश्यामः जनकः जनकः जनकौ जनकाः प्रथमा जनकं जनकौ जनकान्न द्वितीया जनकेन जनकाभ्यां जनकैः तृतीया जनकाय जनकाभ्यां जनकेभ्यः चतुर्थी जनकात् जनकाभ्यां जनकेभ्यः पञ्चमी जनकस्य जनकयोः जनकानां षष्ठी जनके जनकयोः जनकेषु सप्तमी हे जनकः हे जनकौ हे जनकाः इति संबोधन अनेकम् उदाहरणं पश्यामः नृपः इत्यर्थे राजा नृपः नृपौ नृपाः प्रथमा नृपं नृपौ नृपान्न द्वितीया नृपेण नृपाभ्यां नृपैः तृतीया नृपाय नृपाभ्यां नृपेभ्यः चतुर्थी नृपात् नृपाभ्यां नृपेभ्यः पञ्चमी नृपस्य नृपयोः नृपाणां षष्ठी नृपे नृपयोः नृपेषु सप्तमी हे नृपः हे नृपौ हे नृपाः इति संबोधन पिकः कोयल पिकः पिकौ पिकाः प्रथमा पिकं पिकौ पिकान्न द्वितीया पिकेन पिकाभ्यां पिकैः तृतीया पिकाय पिकाभ्यां पिकेभ्यः चतुर्थी पिकात् पिकाभ्यां पिकेभ्यः पञ्चमी पिकस्य पिकयोः पिकाणां षष्ठी पिके पिकयोः पिकेषु सप्तमी हे पिकः हे पिकौ हे पिकाः इति संबोधन चटकः तथा बकः भवन्तः सर्वे एतत् गृहकार्यं कुर्वन्तु अधुना
एकं विशेष महत्व सूचना अहम् अत्र ददामि. यदा यदा शब्द मध्ये र आगच्छति तदा तदा अत्र उच्चारणं न न आगच्छति ण आगच्छति. अत्र र अस्ति तदर्थम् अत्र ण भवति. तृतीया विभक्ति एकवचने, षष्ठी विभक्ति बहुवचने अपि अत्र ण णाम भवति, नाम न भवति. किमर्थम् अत्र र नरः शब्दे र अस्ति तदर्थं यदा यदा र शब्दे भवति तदा तदा तृतीया विभक्त्याः प्रयोगः विभक्त्या प्रयोगः एतत्र भवति नरेण. तदर्थं षष्ठी अपि नराणाम्. तदनन्तरम् अत्र पश्यतु जनकः अस्ति चेत् जनकः जनकेन न भविष्यति. पश्यन्तु अत्र अहं लिखामि तृतीया विभक्ति पश्यन्तु जनकेन जनकाभ्यां जनकैः अस्ति चेत् जनकेन अहं लिखामि जनकेन न लिखामि. किमर्थम् अहं वदामि जनकशब्दमध्ये र शब्द र अक्षरः न अस्ति. जनकशब्दमध्ये र न अस्ति तदर्थं न भवति. यदा जनकशब्दमध्ये र न अस्ति तदर्थं जनकेन न भविष्यति. अस्य उत्तरं जनकेन अस्ति. जनकेन अत्रापि जनकानाम् अहम् अत्र लिखामि पश्यन्तु जनकानाम् एतत् एव उदाहरणम् अस्ति. अत्र अजन्तपुल्लिङ्गशब्दाः प्रकरणं समाप्तः भवति. शुभमध्याह्नः. अधुना वयं सर्वे शब्दरूपप्रकरणमध्ये अजन्तपुल्लिङ्गशब्दाः परन्तु इकारान्तशब्दानि पश्यामः. इकारान्तशब्दाः बहु सन्ति. उदाहरणार्थं मुनि, विधि, रवि, मरीचि, गिरी, सारथी, यति, भूपति. मुनि ऋषि, विधि विविध प्रकार विधि, रवि सूर्य, मरीचि सूर्यस्य किरण, गिरी पर्वत, सारथी सर्वे जानन्ति कृष्णः सारथी भवति, यति अपि योगी, भूपति नृपति महीपति. एतस्य अर्थं भूपतिः अर्थं नृपति महीपति. अधुना वयं सर्वे प्रथमा द्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी सप्तमी सम्बोधना विभक्त्याः ईकारान्तपुल्लिङ्गशब्दानि पश्यामः. एकवचनं द्विवचनं तथा बहुवचनं. कुत्र कुत्र ईकारान्त अस्ति परन्तु दीर्घः अस्ति एतदपि पश्यन्तु. अहम् अत्र रेखाटनं करोमि अनन्तरं भवन्तः सर्वे पश्यन्तु. अत्र प्रथमा विभक्ति पश्यन्तु कविः कवि कवयः, कविं कवि कविन, कविना कविभ्यां कविभिः, कवये कविभ्यां कविभ्यः, कवेः कविभ्यां कविभ्यः, कवेः कव्योः कवीनां, कवौ कव्योः कवीषु, हे कवे हे कवि हे कवयः. कविः अर्थं सर्वे जानन्ति वा? पोयट् और पोएटेस. अत्र पश्यन्तु एकं विशेषम् अत्र तृतीया चतुर्थी तथा पञ्चमी द्विवचनस्य अत्र पश्यन्तु. एतत् एकम् उदाहरणमस्ति.
तदेकं सुलभं भवतां कृते सुलभं एकं पठनं कृते सुलभं एकं पर्यायम् अस्ति अत्र द्विवचनस्य प्रयोगः अत्र तृतीया चतुर्थी तथा पञ्चमी सादृशमेव भवति अत्र अपि एकः अस्ति तदर्थं बहुवचनं चतुर्थी तथा पञ्चमी पश्यन्तु चतुर्थी तथा पञ्चमी विभक्तयः अपि सादृशमेव सन्ति तदर्थम् एव अनेकं पश्यन्तु षष्ठी सप्तमी बहु द्विवचनं सादृशमेव सन्ति अनेकं संबोधनाविभक्ति अपि सुलभ सरलं सुलभं भवति हे कवे हे कवि हे कवयः अत्र पश्यन्तु कवि कवयः हे कवे अत्र एव कविः न अत्र कविः नास्ति परन्तु कवे अस्ति अत्र कविः अस्ति परन्तु अत्र पश्यतु कवि कवि कवयः कवयः तदर्थं प्रथमा तथा संबोधना सादृशं भवन्ति परन्तु एकः एव एकवचनं कवे अत्र अस्ति अधुना नूतनम् उदाहरणं पश्यामः मुनि मुनिः मुनि मुनयः प्रथमा मुनिं मुनि मुनिन द्वितीया मुनिना मुनिभ्यां मुनिभिः तृतीया मुनये मुनिभ्यां मुनिभ्यः चतुर्थी मुनेः मुनिभ्यां मुनिभ्यः पञ्चमी मुनेः मुन्योः मुनीनां षष्ठी मुनौ मुन्योः मुनीषु सप्तमी हे मुने हे मुनि हे मुनयः इति संबोधना अधुना वयं सर्वे मिलित्वा पठामः मम सह सर्वे अपि पठन्तु अधुना विधि अन्येकम् अर्थमस्ति विधि ब्रह्मा विधि अर्थं किमस्ति ब्रह्मा बहु बालिकानां नाम अपि निधि विधि भवति अधुना विधि अर्थं नाना प्रकारमस्ति विधि अधुना विधि पश्यन्तु विधि विधि विधिः विधि विधयः विधिं विधि विधिन्न विधिना विधिभ्यां विधिभिः विधये विधिभ्यां विधिभ्यः विधेः विधिभ्यां विधिभ्यः विधेः विध्योः विधीनां विधौ विधौ विध्योः विधिषु हे विधे हे विधि हे विधयः अधुना रवि पश्यन्तु अत्र रवि शब्दे र अस्ति यत्र यत्र न अस्ति तत्र तत्र अधुना किं भवति र भवति वयं रविना न लिखामः अत्र पश्यन्तु उदाहरणं यदा आगच्छति तदा एव अहं वदामि रवि रविः रवि रवयः प्रथमा रविं रवि रवीन द्वितीया रविन अत्र तृतीया विभक्ति पश्यन्तु कविना अस्ति परन्तु अत्र तृतीया विभक्ति रवि न रवि ण रविना न रविना न रविणा रविणा रविभ्यां रविभिः रवये रविभ्यां रविभ्यः रवेः रविभ्यां रविभ्यः पञ्चमी रवेः रव्योः रवीणां षष्ठी रवौ रव्योः रवीषु सप्तमी हे रवे हे रवि हे रवयः इति संबोधना अत्र षष्ठी विभक्ति अपि पश्यन्तु रवीणां अत्र अहं लिखामि रवीणां अत्र न उच्चारणं न भवति
ण उच्चारणं भवति। मरीचि, मरीचि अर्थम् अहं वद, किम् उक्तवती? किरण। मरीचिः, मरीचि, मरीचयः प्रथमा। मरीचिं, मरीचि, मरीचिन् द्वितीया। मरीचिना, मरीचि, अत्र र अस्ति, तदर्थं वयं किं लिखामः? मरीचिणा, न न मरीचिणा, मरीचिभ्यां, मरीचिभिः। मरीचये, मरीचिभ्यां, मरीचिभ्यः। तदनन्तरं मरीचिभेः, मरीचिभ्यां, मरीचिभ्यः। मरीचेः, मरीचव्योः, मरीचीनां। मरीचवौ, मरीचव्योः, मरीचिषु। हे मरीचे, हे मरीचि, हे मरीचयः इति सम्बोधन। अधुना ये सारथि, यति, भूपति शब्दानि भवतां लिखन्तु। गिरि शब्दं पश्यामः वा? गिरिः, गिरि, गिरयः प्रथम। गिरिं, गिरि, गिरिन् द्वितीय। गिरिणा, गिरिभ्यां, गिरिभिः। गिरये, गिरिभ्यां, गिरिभ्यः। गिरेः, गिरिभ्यां, गिरिभ्यः। गिरेः, गिर्योः, गिरिणां। गिरौ, गिर्योः, गिरीषु। हे गिरे, हे गिरे, हे गिरे, हे गिरि, हे गिरयः। अधुना ईकारान्तपुल्लिङ्गशब्दः समाप्तम्।